प्रधानमंत्री नरेन्द्र मोदी अद्यतः कोविन वैश्विक सम्मेलने विचारान् स्थापयिष्यति। असौ इह एकस्य प्रौद्योगिकी सत्रस्य अपि आयोजनं करिष्यति, येन कोविड मंच प्रभावान् तत्स्वरूपं तकनीक माध्यमेन कथं प्रदास्यत इति चर्चा विषयोऽस्ति। सर्वकारेण पुणे भाग्यनगरयोः केन्द्रीय औषधि प्रयोगशाले कोविड सूच्यौषध परीक्षणाय संस्थापिते पीएम केयर्स फंड कोषा स्थापित प्रयोगशालया सूच्यौषध निर्माण पूर्तौ तीव्रता गमिष्यति। कोरोना संक्रमण स्थिति यथा शैथिल्यं याति तथा आगम निर्गम रोध प्रतिरोध प्रक्रिया क्रम अपि गतिमाप्नोति। उत्तर प्रदेशे 50% शमया उद्घटयिष्यन्ते। विशिष्ट चलचित्र गृहाणि देहल्यां विना दर्शकैः खेल प्रांगण परिसरादिकम् उद्घाटनानुमतिः प्रदत्ताः। संघ प्रमुखेण मोहन भागवतेन डॉक्टर ख्वाजा इफ्तिकार अहमद लिखितस्य मीटिंग ऑफ माइंड ए ब्रिजिंग इनिशिएटिव पुस्तकस्य विहितं विमोचनम्। उक्तं च हिंदू मुसलमान जनान योजनस्य नास्ति आवश्यकता। बांग्लादेशे कोरोना महामार्या दृढ़ प्रतिबंधान्ते अपि एकस्मिन् दिने सर्वाधिक मृत्युवः अभवन्। संक्रांत जन प्रारूपे डेल्टा प्रारूपमस्ति निर्मितं सर्वप्रथम स्ट्रेन इति। विम्बलडने अद्यतः महिला पुरुष वर्गे खेलिष्यन्ते उपान्तिक द्वन्द्वानि जोकोविच रोजर फेडरर इत्यनयोः दत्त दृष्टिभिः अभिष्यति। अभिवादये, अहमस्मि अनीता, अत्र भवतां भवतीनां च स्वागतम् डीडी न्यूज वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। भारतस्य राष्ट्रव्यापी सूच्यौषधीकरणाभियाने कोविन संस्थात्रेण महत् भूमिका दर्शिता। तदनुभवं विश्वेन व्यक्तिकरणाय सोमवासरे अद्य अन्तर्जाल माध्यमेन विश्वसभायाः आयोजनं भविष्यति। प्रधानमंत्री नरेन्द्र मोदी तद्वैश्विक सम्मेलनं मध्याह्नोत्तरं त्रिवादने संबोधयिष्यति। असौ इह एकस्य प्रौद्योगिकी सत्रस्य अपि आयोजनं करिष्यति, येन कोविन मंच प्रभावं तत्स्वरूपं तकनीक माध्यमेन कथं प्रदास्यत इति चर्चा विषयोऽस्ति। अनेन विश्वं पुरतः तकनीक वैशिष्ट्यम् उपस्थापितं यत् नागरिकाणां प्रयोगाय अनुकूलता पंजीकरणं कारणस्य सरल विधिः केन्द्र प्रशासकेभ्यः सूच्यौषधीकरणस्य संचालन प्रबन्धनयोः सहायता सूच्यौषधीकरणस्थले सम्मर्दावरोधे सहायता च लभन्ते। कोविड सूच्यौषधीकरणस्य उत्पादने वृद्धिम् आलक्ष्य सर्वकारेण सूच्यौषधीकरणस्य त्वरित परीक्षणात् प्रवर्तनात् वा पूर्वं तत्प्रमाणीकरणाय अतिरिक्त प्रयोगशालाः स्थापन निर्णयः नीतः। जैव प्रौद्योगिकी विभागः विज्ञान प्रौद्योगिकी मन्त्रालयः भारत सर्वकारेण स्वायत्तानुसन्धान संस्थानयोः पुणे स्थित राष्ट्रीय कोशिका विज्ञान केन्द्रे भाग्यनगर स्थित राष्ट्रीय पशु जैव प्रौद्योगिकी संस्थाने एनआईएबी च परीक्षण सुविधा स्थापिता। पीएम केयर्स फंड ट्रस्ट इत्यस्य सहयोगेन स्वल्पकाले एव संस्थाने अत्याधुनिक सुविधा आरभते। अनेन सूच्यौषधकरण निर्माण पूर्तौ तीव्रता आगमिष्यति। राष्ट्रिय सूच्यौषधीकरणाभियाने अशेषे हि देशे कोविड इत्यनेन सुरक्षायाः 27,35,000 सूच्यौषधयः प्रदत्ताः। स्वास्थ्यकर्मिभ्यः 75,00,000 प्रथम श्रेण्याः कार्यकर्तृभ्यः 72,00,000 सूच्यौषधानि प्रदत्तानि। 18 वर्षेभ्यः 44 वर्षस्य आयुवर्गाय 34,00,000 45 वर्षेभ्य 61 वर्षस्य आयुवर्गाय 97,10,00,000 सूच्यौषधय प्रदत्ताः। तत्रैव 60 वर्षेण अधिक वरिष्ठ नागरिकेभ्य 48,00,000 सूच्यौषधय प्रदत्ताः।
देशे कोरोना विषाणोः दैनिक संक्रमण संख्या अनुदिनं क्षीयते, भारताय साफल्यं लभते। स्वास्थ्य परिवार कल्याण मंत्रालयस्य अनुसारं विगत चतुर्विंशति होरासु भारते एक सप्तत्युत्तर त्रिचत्वारिंशत् नवीनाः संक्रान्ताः प्राप्ताः। देशे सक्रिय संख्यापि संक्षय इदानीं पञ्चाशदुत्तर त्रिशतोत्तर पञ्चाशीति सहस्रोत्तर चतुर्लक्षम् आगता। सक्रिय संक्रमणं संपूर्ण संक्रमणस्य 1.59% एव इदानीम् अस्ति। देशे अधुना पर्यन्तं 870,85,690,00,000 संक्रान्ताः स्वस्थाः अभवन्। विगतादिनं 25तमे दिने दैनिकानां नवीनानां संक्रान्तानां तुलनायां दैनिक स्वास्थ्यमितिः अधिका अस्ति, या इदानीं संवर्ध्य 97% अभवत्। दैनिक संक्रमणमिति 2.34% अस्ति, या 27तमे दिने 5% अपि अल्पमेव वर्तते। देशस्य कतिपयेषु भागेषु कोरोना प्रतिबन्धेषु शिथिलता प्रवर्तते। कतिपयेषु राज्येषु अद्यारभ्य काश्चन सेवाः प्रारम्भाः करणस्य अनुमतिः दत्ताः। अद्य प्रभृति उत्तरप्रदेश सर्वकारस्य नवदिङ्निर्देशानुसारं 50% क्षमतया सह विशिष्ट चलचित्रा ग्रहणानि अपि उद्घाटनाय अनुमताः सन्ति, यत्र प्रवेशाय मुखच्छन्दं करशोधद्रव्यं च परमावश्यकं स्तः। कर्णाटक प्रशासनस्य दिङ्निर्देशानुसारं अद्यारभ्य दीर्घापणेभ्यो धार्मिकस्थलेभ्य अपि उद्घाटनाय अनुमतिः विहिता। बेंगलुरु मध्ये दीर्घापणे कर्मचारिणां प्रायः सूच्यौषधीकरणम् अभवत्। तमिलनाडौ अपि अद्यतः प्रायः द्विमासात् पिनद्ध मन्दिराणि पुनः जनप्रमोदित मानसेभ्य अनावरणाय प्रभवन्ति। तमिलनाडु प्रदेशे 44तमे दिवसे अपि कोरोनायाः समायातानि। गतदिने 68+8,00,000 नूतनानि प्रकरणानि आगतानि। एतस्मिन् 82+3,00,000 रोगिणः स्वस्थीभूताः। कोरोना संक्रमण स्थितिः यथा शैथिल्यं याति तथा आगम निर्गम रोध प्रतिरोध प्रक्रियाक्रमः अपि गतिमाप्नोति। अस्मिन् क्रमे देहल्या आपत् प्रबन्धन प्राधिकरणेन देहल्यां सोमवासरात् विना दर्शकैः खेल प्रांगण परिसरादिकं उद्घाटनाय अनुमतिः दत्ता। अनेन उक्तं यत् अनावरणकाले कोविड मानकानां दृढतया पालनं भवेत्। विवाह समारोहादिषु 50 अतिथयः आगन्तुम् अनुमताः सन्ति। देशस्य विभिन्न भागेषु इयं प्रक्रिया सततं प्रवर्तते। जम्मू कश्मीरे कोरोना प्रकरणेषु अल्पतां दृष्ट्वा प्रशासनेन सप्ताहन्तस्य पिधानादेशस्य अवसानम् उद्घोषितम्। अयं निर्णयः 13 जनपदेषु प्रवर्तितः अस्ति। एतानि स्थलानि सन्ति जम्मू संभागस्य जम्मू कठुआ सांबा पुंछ राजौरी उधमपुरम अथ काश्मीरोपत्यकायाः अनंतनाग बांदीपोरा बारामूला बडगाम गांदरबल पुलवामा शोपियां। सर्वाणि हट्टकानि प्रातः 7 वादनात् सायं 7 वादनं यावत् उद्घाटयिष्यन्ते। यद्यपि प्रतिदिनात्मकः रात्रिकालीनावरोधादेशः साम्प्रतमपि तथैव प्रवर्तयिष्यते। आपणिकाः कोरोना निर्देशानां कठोरतया पालन पुरस्सरं स्थानीय प्रशासनस्य सहायतां सुनिश्चितं करिष्यन्ति इति प्रोक्तमस्ति। विश्रामशालाः भोजनशालाः मनोरञ्जनशालाश्च तत्र प्रारप्स्यते, परं 50% जनानाम् एव प्रवेशः भविष्यति। तोपि जनाः कोरोनाग्रस्ताः नैव भवेयुः अथ कोरोना सूच्यौषधं स्वीकृतवन्तः स्युः इति अवश्यम् अवधेयम्। पुष्कर सिंह धामी उत्तराखण्डस्य मुख्यमन्त्रित्वेन शपथं गृहीतवान्। राज्यपाल बेबी रानी मौर्यया अस्मै पदस्य गोपनीयतायाः च शपथवचांसि कारितानि। पुष्करः राज्यस्य 11 मुख्यमन्त्री अस्ति। धामिना साकं 11 मन्त्रिभिः अपि शपथं गृहीतम्। अवसरेऽस्मिन् प्रधानमन्त्री नरेन्द्र मोदी अमितशाह राजनाथ सिंहश्च नवनियुक्त मुख्यमन्त्रिणे शुभकामना सन्देशान् उक्तवन्तः। संघ प्रमुखेण मोहन भागवतेन निगदितं यत् हिन्दू यवनाः सदैव परस्पर सम्बद्धाः सन्ति, सममेव समाजाय सुदृढतामपि प्रयच्छन्ति।
गाजियाबादे एकस्य पुस्तकस्य विमोचनावसरे तेनोदीरितं यत् भारतदेशं विश्वगुरु विनिर्माणाय सर्वे मिलित्वा एव प्रयासं कुर्युः। हमारा संकल्प सत्य है, इरादा पक्का है, पवित्र है, किसी के विरोध में नहीं, किसी की प्रतिक्रिया में नहीं। तो दुनिया चाहे जो समझे, हम तो अपना काम करते चले जा रहे हैं और हमको पता है, केवल भरोसा नहीं, मेरे जैसे को तो पता है कि हम जो करेंगे उससे सबका भला होगा, किसी का बुरा नहीं होगा। बांग्लादेशे कोरोना महामार्यां दृढ़ प्रतिबंधान्ते अपि एकस्मिन् दिने सर्वाधिकाः 53,100 जनाः मृताः। यस्यान्ते मृतक संख्या वर्धित्वा 65,15,000 जाता। तत्रैव सर्वाधिकाः 161,600+ नवाः संक्रान्ताः प्राप्ताः। बांग्लादेशे डेल्टा प्रारूप कारणात् कोरोना संक्रांत संख्या प्रवर्धते। वर्षस्य तृतीय ग्रैंड स्लैम विम्बल्डने अद्यतः महिला पुरुष वर्गे उपांतिक द्वंद्वानि खेलिष्यन्ते, यत्र विंशतिवारस्य ग्रैंड स्लैम विजेत्री स्विट्जरलैंडस्य रोजर फेडरर इत्यस्मिन्, विश्वस्य च प्रथमस्य सर्बियायाः नोवाक जोकोविच इत्यस्मिन् दत्तदृष्टिर्भिः भविष्यति। फेडरर अस्यां क्रीडायां 4,100+ जयेन सह 18 उपांतिके प्राप्तः। तत्रैव महिला एकलवर्गे अपि इगा स्वियाटेक, कैरोलिना पिस्लेवकोवा, मैडिसन किस, एश्ले बार्टी च सदृशाः खेलिष्यन्ति। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।